द्वितीयोऽध्यायं प्रारम्भः। ॐ मध्यमचरित्रस्य विष्णुऋषिः महालक्ष्मीर्देवता उष्णिक्छन्दः शाकम्भरी शक्तिः दुर्गा बीजं वायुस्तत्त्वं यजुर्वेदस्वरूपं श्रीमहालक्ष्मी प्रीत्यर्थे मध्यमचरित्रजपे विनियोगः। ध्यानम् अक्षस्रक्परशं गदेषु कुलिशं पद्मं धनुष्कण्डिकां दण्डं शक्तिमशं च जन्मजलजं घण्टां सुराभाजनं शूलं पाशसुदर्शने च दधतीं हस्तैः प्रसन्नानां सेवे शैरिभमर्दिनीमिह महालक्ष्मीं सरोजस्थिताम्। ॐ ह्रीं अर्षिरुवाच देवासुरमभूद्युद्धं पूर्णसप्तशतं पुरा महिषे सुराणामधिपे देवानां च पुरन्दरे तत्रासुरैर्महावीर्यैर्देवसैन्यं पराजितं जित्वा च सकलान् देवानिन्द्रो भून् महिषासुरः। ततः पराजिता देवाः पद्मयोनिं प्रजापतिं पुरस्कृत्य गतास्तत्र यत्रेष गरुडध्वजौ यथा वृत्तं तयोस्तत्तन्महिषासुरचेष्टितं त्रिदशाः कथयामासुः देवाभिभवविस्तरम्। सूर्येन्द्राग्निलेन्दूनां यमस्य वरुणस्य च अन्येषां चाधिकारान् स स्वयमेवाधितिष्ठति। स्वर्गान् निराकृताः सर्वे तेन देवगणा भुवि विचरन्ति यथा मर्त्या महिषेण दुरात्मना। एतद्वः कथितं सर्वममरारिविचेष्टितं शरणं वः प्रसन्नास्मो वधस्तस्य विचिन्त्यताम्। इत्थं निशम्य देवानां वचांसि मधुसूदनः चकारकोपं शम्भुश्च भ्रुकुटीकुटिलाननौ। ततोऽतिकोपपूर्णस्य चक्रिणो वदनात्ततः निश्चक्राममहत्तेजो ब्रह्मणः शङ्करस्य च अन्येषां चैव देवानां शक्रादीनां शरीरतः निर्गतं सुमहत्तेजस्तच्चैक्यं समगच्छत। अतीव तेजसः कूटं ज्वलन्तमिव पर्वतं ददृशुस्ते सुरास्तत्र ज्वालाव्याप्तदिगन्तरम्। अतुलं तत्र तत्तेजः सर्वदेव शरीरजम् एकस्थं तव भूर्नारी व्याप्तलोकत्रयं त्विषा यदभूच्छां भवन्तेजस्तेनाजायत तन्मुखं याम्येव चाभवन् केशा बाघवो विष्णुतेजसा सौम्येन स्तनयोर्युग्मं मध्यं चैन्द्रेण चाभवतु वारुणेन च जङ्घोरुनितम्बस्तेजसा भुवः ब्रह्मणस्तेजसा पादौ तदङ्गुल्योऽर्कतेजसा वसूनां च कराङ्गुल्यः कौबेरेण च नासिका तस्यास्तु दन्ताः सम्भूताः प्राजापत्येन तेजसा नयनत्रतयं जज्ञे तथा पावकतेजसा भ्रुवौ च सन्ध्ययोस्तेजः श्रवणावनिलस्य च अन्येषां चैव देवानां सम्भवस्तेजसां शिवा। ततः समस्तदेवानां तेजो राशिसमुद्भवां तां विलोक्य मुदं प्रापुरमरा महिषार्दिताः। शूलं शूलाद्विनिष्कृत्य ददौ तस्यै पिनाकधृगु चक्रं च दत्तवान् कृष्णः समुत्पाद्य स्वचक्रतः। शङ्खं च वरुणशक्तिं ददौ तस्यै हुताशनः मारुतो दत्तवांश्चापं बाणपूर्णे तथेषुधी। वज्रमिन्द्रः समुत्पाद्य कुलिशादमराधिपः ददौ तस्यै सहस्राक्षो घण्टामैरावताद्गजात् कालदण्डाद्यमोदण्डं पाशं चाम्बुपतिर्ददौ प्रजापतिश्चाक्षमालां ददौ ब्रह्मा कमण्डलुम् समस्तरोमकूपेषु निजरश्मीन् दिवाकरः
कालश्च दत्तवान् खड्गम् तस्याश्चर्म च निर्मलम् क्षीरोदश्चामलम् हारमजरे च तथाम्बरे चूडामणिम् तथा दिव्यम् कुण्डले कटकानि च अर्धचन्द्रम् तथा शुभ्रम् केयूरान् सर्वबाहुषु नूपुरौ विमलौ दद्वतु ग्रैमेयकमनुत्तमम् अङ्गुलीयकरत्नानि समस्तास्तङ्गुलीषु च विश्वकर्मारदौ तस्यै परशुं चाति निर्मलम् अस्त्राण्यनेकरूपाणि तथा भेत्यम् च दंशनम् अम्लानपङ्कजाम् मालाम् शिरश्शिरपि चापराम् अरदज्जलधिस्तस्यै पङ्कजम् चातिशोभनम् हिमवान् वाहनम् सिंहम् रत्नानि विविधानि च ददावशून्यम् सुरजा पादपात्रम् धनाधिपः शेषश्च सर्वनागेशो महामणिविभूषितम् नागहारम् ददौ तस्यै धत्तेजः पृथिवीमिमाम् अन्यैरपि सुरैर्देवी भूषणैरायुधैस्तथा सम्मानिता ननादोच्चैः साट्टहासम् मुहुर्मुहुः तस्या नादेन घोरेण कृच्छ्रमा पूरितम् नभः अमायताति महता प्रतिशब्दो महानभूत् चक्षुः सकला लोकाः समुद्राश्च जगम्पिरे चचाल वसुधा चेलुः सकलाश्च महीधराः जयेति देवाश्च मुदाता मूचुः सिंहवाहिनीम् तुष्टुर्मुनयश्चैनाम् भक्तिनम्रात्ममूर्तयः दृष्ट्वा समस्तम् संक्षुप्तम् त्रैलोक्यममरारयः सन्नद्धाखिलसैन्यास्ते समुत्तस्थुरायुधाः आह किमेतदिति क्रोधादाभाष्य महिषासुरः अभ्यधावत तम् शब्दमशेषैः असुरैर्वृतः स तदर्श ततो देवीम् व्याप्तलोकत्रयान्तिषा पादाक्राञ्च नतभुवम् किरीटोल्लिखिताम्बराम् शोभिताशेषपातालाम् धनुर्जा निस्वनेन ताम् दिशो भुजसहस्रेण समन्ताद्व्याप्य संस्थिताम् ततः प्रववृते युद्धम् तया देव्या सुरद्विषाम् शस्त्रास्त्रैर्बहुधा मुक्तैः आदीपितदिगन्तरम् महिषासुरसेनानी शिक्षुराब्जो महासुरः युधे चामरश्चान्यैः चतुरङ्गबलान्वितः रथानामयुतैश्चद्भिः उदग्राब्जो महासुरः अयुध्यतायुतानाम् च सहस्रेण महाहनुः 50 युतैरशिलो महासुरः अयुतानाम् शतैश्चद्भिर्बाष्कलो युधे रणे गजवादिसहस्रौघैः अनेकैः परिवारितः वृतो रथानाम् कोट्या च युद्धे तस्मिन्न युध्यत बिडालाक्षयुतानाम् च 50 युयुधे संयुगे तत्र रथानाम् परिवारितः अन्ये च तत्रायुधशः रथनागहयैर्वृताः युयुधुः संयुगे देव्या सह तत्र महासुराः कोटिकोटिसहस्रैस्तु रथानाम् दन्तिनाम् तथा हयानाम् च वृतो वृद्धे तत्राभून्महिषासुरः तोमरैर्भिन्दिपालैश्च शक्तिभिर्मुसलैस्तथा युयुधुः संयुगे देव्या खड्गैः परशुपट्टिशैः केचिच्च चिक्षुपुशक्तिः केचित् पाशांस्तथा परे देवीम् खड्गप्रहारैस्तु ते ताम् हन्तुम् प्रचक्रमुः सापि देवी तदस्तानि शस्त्राण्यस्त्राणि चण्डिका लीलजैव प्रतिच्छेद निजशस्त्रास्त्रपरिशिणी अनायस्तानना देवी स्तूयमानासुरर्षिभिः मुमोचासुरदेहेषु शस्त्राण्यस्त्राणि चेष्टरि सोऽपि क्रुद्धो धुतसटो देव्या वाहनकेसरी चचारासुरसैन्येषु वनेष्विव हुताशनः निःश्वासान्मुचेयांश्चायुध्यमानारणेऽम्बिका त एव सद्यः सम्भूता गणाः शतसहस्रशः युयुधिष्ठे परशुभिः भिन्दिपालाशिपट्टिशैः
నాశయంతోసురగణాన్ దేవీ శక్ష్యుపబృంహితాః అవాదయంత పటహాన్ గణాః శంఖాంస్తథా పరే మృదంగాంశ్చ తథైవాన్యే తస్మిన్ యుద్ధ మహోత్సవే తతో దేవీ త్రిశూలేన గదయా శక్తివృష్టిభిః ఖడ్గాదిభిశ్చ శతశో నిజగాధమాసురాన్ను పాతయామాస చైవాన్యాన్ను ఘంటాస్వన విమోహితాన్ను అసురాన్ భువిపాసేన బద్ధ్వా చాన్యానకర్షయతు కేచిద్విధా కృతాస్తీక్ష్ణైః ఖడ్గపాతైస్తథా పరే విపోధితా నిపాతేన గదయా భువిశేరతే వేముశ్చ కేచిద్రుధిరం ముసలేన భృశం హతాః కేచిన్నిపతితా భూమౌ భిన్నాః శూలేన వక్షసి నిరంతరాశ్చ రౌఘేణ కృతాః కేచిద్రణాజిరే శ్యేనానుకారిణ ప్రాణాన్ మముచిస్త్రిదశార్దనాః కేశాంచిద్బాహవశ్చిన్నాశ్చిన్నగ్రీవాస్తథా పరే శిరాంసి పేతురన్యేషామన్యే మధ్యే విదారితాః విచ్ఛిన్నజంఘాస్త్వపరే పేతుర్వ్యాం మహాసురాः ఏకబాహ్పక్షిచరణా కేచిద్దేవ్యాద్విధా కృతాः చిన్నేపి చాన్యే శిరసి పతితాః పునరుత్థితాः కబంధాయుర్దేవ్యా గృహీత పరమాయుధాః న నృతుశ్చాపరే తత్ర యుద్ధే తూర్యలయాశ్రితాః కబంధాశ్చిన్న శిరసః ఖడ్గశక్తివృష్టిపాణయః తిష్ఠ తిష్ఠేతి భాషంతో దేవీ మన్యే మహాసురాः పాతితైరథనాగాశ్చైః అసురైశ్చ వసుంధరా అగమ్యాసా భవత్తత్రాజత్రాభూత్ సమహారణః శోణితౌఘా మహానద్యా సత్యస్తత్ర ప్రశుశ్రూః మధ్యే చ సురైన్యశ్చ వారణాసురవాజినాం క్షణేన తన్మహాసైన్యమసురాణాం తథాంబికా నిన్యే క్షయం యథా వహ్నిస్తృణదారు మహాచయం సచ సింహో మహానాదముత్సుజన్ ధృతకేసరః శరీరేభ్యో మరారీణామసూనివ విచిన్వతి దేవ్యా గణైశ్చ తైస్తత్ర కృతం యుద్ధం మహాసురైః యథైషాంతరిషుర్దేవాః పుష్పవృష్టిముచో దివి. ఓం ఇది శ్రీమార్కండేయ పురాణే సావన్నికే మన్వంతరే దేవీ మాహాత్మ్యే మహిషాసుర సైన్యవధో నామ ద్వితీయోऽధ్యాయః.